हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनन्तमो द्राधर्षकृतज्ञ कृतिकात्मवान् सुरेश शरणं शर्म विश्वहिता प्रजाभवः अहस्रमः सरोजाल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरक्षितः वृषादिर्गेयात्मा सर्वयोगविश्रितः वसुरवस्य मनः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषधर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोगी श्रीश्रवाः अमृतः शाश्वतस्तादुर्वरारोहो महातपाः सर्वः सर्वविद्वानो विश्वसेनो जनार्दनः वेदो वेदविदव्यक्तो वेदांगो वेदविक्रमिः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्युगः चतुर्दंशशतभुजः राजेश्वरभोजनं भोक्ता स विष्णुर्जगदादिः अनघो विजयो जेता विश्वयोगी पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघश्चिरोदितः अतीन्द्रः सङ्ग्रहः